सत्यम् परम् परगुम् सत्यगुम् सत्येन न सुवर्गान् लोकाच्यवन्ते कदाचन सतागुम् हि सत्यम् तस्मात् सत्ये रमन्ते तप इति तपो नानशनात् परम् यद्धि परम् तपस्तद्दुद्धर्षम् तद्दुरादर्शम् तस्मात् तपसि रमन्ते तम इति नियतम् ब्रह्मचारिणस्तस्माद्दमे रमन्ते शम इत्यरण्ये मुनयस्तस्माच्छमे रमन्ते दानमिति सर्वाणि भूतानि प्रशगुम् सन्ति दानान्नाति दुश्चरम् तस्माद्दाने रमन्ते धर्म इति धर्मेण सर्वमिदम् परिगृहीतम् धर्मान्नाति दुष्करम् तस्माद्धर्मे रमन्ते प्रजन इति भूयागुंसस्तस्माद्भूयिष्ठाः प्रजायन्ते तस्माद्भूयिष्ठाः प्रजनने रमन्ते अग्नय इत्याह तस्मादग्नय आधातव्या अग्निहोत्रमित्याह तस्मादग्निहोत्रे रमन्ते यज्ञ इति यज्ञो हि देवास्तस्माद्यज्ञे रमन्ते मानसमिति विद्वागुंसस्तस्माद्विद्वागुंस एव मानसे रमन्ते न्यास इति ब्रह्मा ब्रह्मा हि परः परो हि ब्रह्मातानि वा एतान्यपराणि परागुंसि न्यास एवात्यरे च यद्य एवम् वेदेत्युपनिषत्। प्राजापत्यो हारुणिः सुपर्णेयः प्रजापतिम् पितरमुपससार किम् भगवन्तः परमम् वदन्तीति तस्मै प्रोवाच सत्येन वायुरावाति सत्येनादित्यो रोचते दिवि सत्यम् वाचः प्रतिष्ठा सत्ये सर्वम् प्रतिष्ठितम् तस्मात् सत्यम् परमम् वदन्ति तपसा देवा देवतामग्र आयन् तपसर्षयः सुवरन् वविन्दन् तपसा सपत्नान् प्रणुदामारातीस्तपसि सर्वम् प्रतिष्ठितम् तस्मात् तपः परमम् वदन्ति दमेन दान्ताः किल्बिषमवधून्वन्ति दमेन ब्रह्मचारिणः सुवरगच्छन्दमो भूतानाम् दुराधर्षम् दमे सर्वम् प्रतिष्ठितम् तस्माद्दमः परमम् वदन्ति शमेन शान्ताः शिवमाचरन्ति शमेन नाकम् मुनयोन्वविन्दन् क्षमो भूतानाम् दुराधर्षम् क्षमे सर्वम् प्रतिष्ठितम् तस्माच्छमः परमम् वदन्ति दानै यज्ञानाम् वरूथम् दक्षिणा लोके दातारगुम् सर्वभूतान्युपजीवन्ति दानेनारातीरपानुदन्त दानेन द्विषन्तो मित्रा भवन्ति दाने सर्वम् प्रतिष्ठितम् तस्माद्दानम् परमम् वदन्ति धर्मो विश्वस्य जगतः प्रतिष्ठा लोके धर्मिष्ठम् प्रजा उपसर्पन्ति धर्मेण पापमपनुदति धर्मे सर्वम् प्रतिष्ठितम् तस्माद्धर्मम् परमम् वदन्ति प्रजननम् वै प्रतिष्ठा लोके साधु प्रजायास्तन्तुम् तन्वानः पितृणामनृणो भवति तदेव तस्या अनृणम् तस्मात् प्रजननम् परमम् वदन्त्यग्नयो वै त्रयी विद्या देवयानः पन्थागार्हपत्यर्पृथिवीरथन्तरमन्वाहार्यपचनम् यजुरन्तरिक्षम् वामदेव्यमाहवनीयः सामसु वर्गो लोको बृहत्तस्मादग्नीन् परमम् वदन्त्यग्निहोत्रगुम् सायम् प्रातर्गृहाणाम् निष्कृतिः सृष्टगुम् सुहुतम् यज्ञक्रतूनाम् प्रायणगुम् सुवर्गस्य लोकस्य ज्योतिस्तस्मादग्निहोत्रम् परमम् वदन्ति यज्ञ इति यज्ञेन हि देवा दिवङ्गता यज्ञेनासुरानपानुदन्त यज्ञेन द्विषन्तो मित्रा भवन्ति यज्ञे सर्वम् प्रतिष्ठितम् तस्माद्यज्ञम् परमम् वदन्ति मानसम् वै प्राजापत्यम् पवित्रम् मानसेन मनसा साधु पश्यति मानसा ऋषयः प्रजा असृजन्त मानसे सर्वम् प्रतिष्ठितम् तस्मान्मानसम् परमम् वदन्ति न्यास इत्याहुर्मनीषिणो ब्रह्माणम् ब्रह्मा विश्वः कतमः स्वयम्भु प्रजापतिः संवत्सर इति संवत्सरोऽसावादित्यो य एष आदित्ये पुरुषः स परमेष्टे ब्रह्मात्मायाभिरादित्यस्तपति रश्मिभिस्ताभिः पर्जन्यो वर्षति पर्जन्येनौषधिवनस्पतयः प्रजायन्त ओषधिवनस्पतिभिरन्नम् भवत्यन्नेन प्राणाः प्राणैर्बलम् बलेन तपस्तपसा श्रद्धा श्रद्धया मेधा मेधया मनीषा मनीषया मनो मनसा शान्तिः शान्त्या चित्तम् चित्तेन स्मृतिः स्मारज्ञस्मारेण विज्ञानम् विज्ञानेनात्मानम् वेदयति तस्मादन्नम् तदन् सर्वान्येतानि ददात्यन्नात् प्राणा भवन्ति भूतानाम् प्राणैर्मनो मनसश्च विज्ञानम् विज्ञानादानन्दो ब्रह्मयोनिः स वा एष पुरुषः पञ्चधा पञ्चात्मा येन सर्वमिदम् प्रोतम् पृथिवी चान्तरिक्षम् च द्यौश्च दिशश्चावान्तरदिशाश्च स वै सर्वमिदम् जगत्स सभूतगुम् स भव्यम् जिज्ञास क्लृप्तऋतचारयिष्ठाः श्रद्धा सत्यो महस्वान् तपसो वरिष्ठा ज्ञात्वा तमेवम् मनसा हृदा च भूयो न मृत्युमुपयाहि विद्वान् तस्मान्यासमेषाम् तपसामतिरिक्तबाहुर्वसुरन्वो विभोरसि प्राणे त्वमसि सन्धाता ब्रह्मन् त्वमसि विश्वधृत्तेजोदास्त्वमस्यग्निरसि वर्चोदास्त्वमसि सूर्यस्य द्युम्नोदास्त्वमसि चन्द्रमस उपयामगृहीतोऽसि ब्रह्मणे त्वामहस ओमित्यात्मानं युञ्जीतैतद्वै महोपनिषदम् देवानाम् गुह्यम् यदेवम् वेद ब्रह्मणो महिमानमाप्नोति तस्माद्ब्रह्मणो महिमानमित्युपनिषत्। तस्यैवम् विदुषो यज्ञस्यात्मा यजमानः श्रद्धा पत्नी शरीरमिध्ममुरो वेदल्लोमानि बर्हिर्वेदः शिखा हृदयम् यूपः काम आज्यम् मन्यः पशुस्तपोऽग्निर्दमः शमयिता दक्षिणा वाग्घोता प्राणमुद्गाता चक्षुरध्वर्युर्मनो ब्रह्मा श्रोत्रमग्नीद्याबध्रियते सा दीक्षा यदश्नाति तद्धविर्यत्पिबति तदस्य सोमपानम् यद्रमते तदुपसदो यत्सञ्चरत्युपविशद्युत्तिष्ठते च स प्रपद्यो यन्मुखम् तदाहवनीयो या व्याहृतिराहुतिर्यदस्य विज्ञानम् तज्जुहोति यत्सायम् प्रातरत्य तत्समिधम् यत्प्रातर्मध्यन्दिनकम् सायम् च तानि सवनानि ये अहोरात्रे ते दर्शपूर्णमासो ये अर्धमासाश्च मासाश्च ते चातुर्मास्यानि यगतभस्ते पशुबन्धा ये संवत्सराश्च परिवत्सराश्च ते हर्गणाः सर्ववेदसंवा एतच्छत्रम् यन्मरणम् तदववृथ एतद्वै जरामर्यमग्निहोत्रगुम् सत्रम् य एवम् विद्वानुदगयने प्रमीयते देवानामेव महिमानम् गत्वादित्यस्य सायुज्यम् गच्छत्यथ यो दक्षिणे प्रमीयते पितॄणामेव महिमानम् गत्वा चन्द्रमसः सायुज्यगुम् स लोकतामाप्नोत्येतौ वै सूर्या चन्द्रमसोर्महिमानौ ब्राह्मणो विद्वानभिजयति तस्माद्ब्रह्मणो महिमानमाप्नोति तस्माद्ब्रह्मणो महिमानमित्युपनिषत्। सहना भवतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।